श्रीगुरुभ्यो नमः। श्रूयते खलु? आम् श्रूयते। आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अवगतं खलु ह्यस्तनम्? आम् यः एतावदेव अस्माभिः चिन्तितमासीत् अग्रहणपक्षे वर्णेकदेशः वर्णग्रहणेन न गृह्यन्ते इति पक्षे णत्वे कर्तव्ये ऋकारग्रहणं कर्तव्यम् इति चेत् नास्ति। तत्र अव्यवाय व्यवायेऽपि इत्युक्तत्वात् सिद्ध्यति इति चेत् नास्ति। ये वर्णैकदेशाः वर्णग्रहणे कीदृशाः वर्णैकदेशाः गृह्यन्ते इति चेत् ये व्यपवृत्ताः अपि उपलभ्यन्ते तादृशाः केवलं वर्णग्रहणेन गृह्यन्ते, न तु अन्येऽपि इति कृत्वा अयं यः अजभक्तः वर्तते सः व्यपवृत्तत्वेन कुत्रापि न उपलभ्यते इत्यतः तस्य ग्रहणं न भवति। अतः तद् व्यवधायकः भवति सः इत्यतः ग्रहणपक्षेऽपि णत्वं साधयितुं न शक्यते इति उक्ते सति अग्रे पुनः ग्रहणवादिना उच्यते नास्ति योगविभागं कृत्वा साधयामि। शाभ्यां नोणसमानपदे इति सूत्रानन्तरं यद् अट्कुप्वाङ्नुं व्यवायेऽपि इति सूत्रं पठितं, तत्र व्यवाये इति एकं सूत्रं क्रियते, अट्कुप्वाङ्नुं भिः इति एकं सूत्रं क्रियते। तत्र व्यवाये इत्यनेन सूत्रेण साध्यते। हि किमर्थम् अट्कुप्वाङ्नुम् इति सूत्रम् इति चेत् तत्तु नियमार्थं भविष्यति। कः नियमः तेन क्रियते इति चेत् यदि अक्षरसमाम्नायिकैः व्यवधानं तर्हि केवलं अट्कुप्वाङ्नुम्भिः एव व्यवधानम् अस्ति चेत् नत्वं भवति, न तद्भिन्नानां व्यवधाने सति इति नियमः अपि तत्र कृतः। तदपि ह्यः अस्माभिः चिन्तितम्। इतः परम् अग्रे अग्रहणवादिनः आशयः कः इति वक्तव्यमस्ति। पङ्क्तिं पठन्ति वा? एवं खलु? एतावत् अवगतम्। अत्र किमपि नास्ति प्रष्टव्यम्। श्रूयते खलु ध्वनिः? अग्रहणवादिभाष्यम् हा आम् श्रूयते। हा पठन्तु। अग्रहणवादिभाष्यम् यस्यापि न गृह्यन्ते तस्याप्येष न दोषः आचार्यप्रवृत्तिर्ज्ञापयति भवति ऋकारात् न नत्वमिति। यदयं क्षुब्नादिषु नृन नृनमनशब्दं पठति। एतावता ग्रहणवादिना योगविभागं कृत्वा नत्वं साधितम्। इतः परम् अग्रहणवादी वदति मम मतेऽपि दोषः नास्ति। मम अग्रहणवादिनः मतेऽपि नत्वं साधयितुं शक्नुमः इति सः नत्वं साधयितुं यतते इदानीम्। कथम् इत्युक्ते आचार्याणाम् एकं सूत्रमेव तत्र ज्ञापकं भवति। कथम् इति चेत् तत्र क्षुभ्नादिषु च इति एकं सूत्रमस्ति। क्षुभ्नादिषु च इत्यनेन सूत्रेण क्षुभ्नादि इति एकः गणः अस्तु वा? तर्हि क्षुभ्नादिगणे पठितानां पठिताः ये शब्दाः सन्ति तत्र यः नकारः वर्तते तस्य णत्वं न भवति इति निषेधः क्रियते। क्षुभ्नादिगणे पठिताः ये शब्दाः तत्र यद् णत्वं नकारस्य यद् णत्वं प्राप्तं तद् निषिध्यते क्षुभ्नादिषु च इत्यनेन सूत्रेण। सम्यक् वा? सूत्रस्य अर्थः अवगतः वा? क्षुभ्नादिगणे पठितानां शब्दानां नस्य णत्वं न भवति इति सूत्रस्य अर्थः। इदानीं तत्र क्षुभ्नादिगणे नृनमन इत्यपि एकः शब्दः पठितः। नृनमन अत्र यदि पश्यन्तु, यदि ऋकारात्
परस्य नस्य णत्वं यदि प्राप्यते, इदानीं पश्यन्तु, ऋकारात् परे विद्यमानस्य नकारस्य णत्वं न भवति। किमर्थम् इत्युक्ते ऋकारे विद्यमानः यः रेफः वर्तते सः रेफः न गृह्यते इत्यतः रेफपरकत्वं न प्राप्यते। तर्हि अत्र किं न स्यात्? णत्वं स्यात् वा? न न स्यात् खलु। नृनमन इत्यत्र वस्तुतः णत्वं नैव प्राप्तम्। यदि तत्र णत्वमेव न स्यात् तर्हि किमर्थं तत्र गणे पाठः कर्तव्यः? निषेधार्थं खलु। गणे कुतः पाठः क्रियते इत्युक्ते णत्वस्य निषेधार्थं। यदि णत्वं प्राप्तं तर्हि खलु निषेधः वक्तव्यः। यदि ऋकारात् परस्य नस्य णत्वमेव न स्यात् तर्हि निषेधः अपि व्यर्थः स्यात्। परन्तु निषेधस्तु क्रियमाणः अत्र। तर्हि निषेधः क्रियमाणः इति कृत्वा निषेधादेव किं ज्ञायते इत्युक्ते ऋकारात् परस्य नस्य णत्वं भवति इति ज्ञाप्यते। ज्ञातं वा? आचार्य। आम्। तर्हि आचार्याणां सूत्रमेव ज्ञापकमस्ति अग्रहणपक्षेऽपि ऋकारात् परे विद्यमानस्य नकारस्य णत्वं भवितुमर्हति इत्यत्र। तदेव तत्र लिख्यते भाष्ये, यस्यापि न गृह्यन्ते तस्याप्येषः न दोषः। आचार्य प्रवृत्तिर्ज्ञापयति भवति ऋकारात् नः णत्वम् इति। यदयं क्षुभ्नादिषु नृनमन शब्दं पठति, तत्र नृनमन शब्दः एव शब्दस्य यः पाठः कृतः गणे सः पाठः एव ज्ञापकः भवति। एवम् अग्रहणवादिना उक्ते सति इतः परं ग्रहणवादी वदति नास्ति, इदं ज्ञापकं भवितुं नार्हति। क्षुभ्नादिगणे नृनमन शब्दस्य यः पाठः कृतः सः पाठः एव ज्ञापकः इति भवद्भिः इदानीम् उच्यमानं। परन्तु क्षुभ्नादिगणे पठितः यः नृनमन शब्दः सः तत्र ज्ञापकः भवितुं नार्हति इति ग्रहणवादिनः आशयः। तर्हि किमर्थं, किं प्रयोजनं तस्य? किञ्चित् प्रयोजनं चेत् तद् ज्ञापकं भवितुं नार्हति। सत्यं खलु? तर्हि किमिदानीं तस्य प्रयोजनं वक्तव्यं। तत् प्रयोजनम् इतः परम् उच्यते। किं प्रयोजनम् इति चेत् वृद्ध्यर्थमेतत् स्यात् नार्नमनिः। तत्र नृनमन इति शब्दः वर्तते, अस्तु वा? नृनमन इति शब्दात् अत इञ् इति सूत्रेण इञ् प्रत्ययः क्रियते, अस्तु वा? नृनमन इति शब्दात् अत इञ् इत्यनेन सूत्रेण इञ् प्रत्यये अयम् इञ् प्रत्ययः तद्धितः इति कृत्वा तद्धिते श्वचामादेः इत्यनेन सूत्रेण आदिवृद्धिः तदा किं भवति? नार्नमनि इति रूपं सिद्ध्यति, अस्तु वा? अत्र पश्यन्तु, इदानीं नार् इति रेफः वर्तते, सम्यक्? नार् इति रेफः वर्तते, तस्मात् परस्य नस्य णत्वं प्राप्तम् इदानीं, सम्यक् वा? यदा वृद्धिः क्रियते तदा वृद्धिः रपरः, तत्र वृद्धिर्रपर आदिश्यते, अतः तदा किं स्यात्? रेफपरकत्वं प्राप्यते इदानीं। तर्हि रेफपरकत्वं प्राप्यते इत्यतः अधुना किं प्राप्तं? नकारस्य णत्वं प्राप्तम्। अतः तद्वारणाय क्षुभ्नादिगणे पाठः कृतः वर्तते इत्यतः अयं पाठः न व्यर्थः। तर्हि सः पाठः व्यर्थः सन् ऋकारात् परस्य नस्य णत्वं भवति इत्यत्र ज्ञापकः अपि भवितुं नार्हति इति ग्रहणवादिनः आशयः। अवगतम्? आचार्ये अत्र शङ्का अस्ति। यतोहि नृनमन इति यः शब्दः अस्ति खलु पूर्वं किञ्चित् उपरि करोति वा आचार्य?
कृपया तत्र हा आम् आम् सम्यक् आचार्य, धन्यवादः आचार्य। नृनमन इति शब्दमस्ति खलु, तत्र आचार्य एतत् रसाभ्याम् अत्र एतत् साक्षात् रसाभ्यां नोणः समानपदे इति सूत्रमायाति, किन्तु तत्तु अष्टमे गणे अस्ति, यत् अध्याये, क्षम्यतां, त्रिपाद्याम् अस्ति। तर्हि पूर्वम् एव कथम् एतत्तु अन्ते एव योजयामः, तर्हि वृद्धेः यत् किमन्ते योजनीयम्? सूत्रं रसाभ्यां नोणः तु अन्ते एव आयाति खलु आचार्य, तर्हि पूर्वमेव कथम् अत्र वयं णत्वं कुर्मः? यतोहि पूर्वं सपाद्याम् इत्युक्ते एतत् सूत्रमस्ति तद्धित प्रत्ययेषु, ते तु पञ्चमाध्याये भवति खलु। आम्, अस्तु तद्धित प्रत्यय, आम्। तर्हि पञ्चमाध्यायस्य एव पूर्वम् आयाति। एतत्तु त्रिपाद्याम् अस्ति सूत्रं रसाभ्यां नोणः समानपदे, तर्हि पूर्वमेव कथम् अत्र योजयामः? पूर्वं तु वृद्धिः एव भवेत्, पूर्वमेव। तर्हि एतत् कथं सङ्गच्छति एतत् वाक्यं यत् अत्र किं वाक्यम्? इत्युक्ते णत्वस्य कृते एतत् ज्ञापकम् अस्ति इति उक्तमस्ति। यतोहि णत्वं न कृतमस्ति, तेन अत्र ज्ञापकं भवति यत् अत्र रेफ स्वीकृतमस्ति, तेन अत्र णत्वं न जातं। किन्तु सूत्रस्य प्रसक्तिः अत्र पूर्वं कथम् आयाति? पूर्वं तु तद्धित प्रत्ययस्य एव भवति इत्युक्ते सम्यक्। पूर्वं इदानीं पश्यन्तु, पूर्वं सूत्रं यदस्ति क्षुब्नादिषु च इति यत् सूत्रं, तत् सूत्रं किमर्थमस्ति इत्युक्ते ये शब्दाः तद्गणे पठिताः तेषां किं न भवति, णत्वं न भवति इति निषेधार्थं तत् सूत्रमस्ति। सम्यक् वा? आम्, तर्हि क्षुब्नादिगणेषु वा? क्षुब्नादिषु च इति यत् सूत्रं, तत् सूत्रं किमर्थम् इत्युक्ते णत्वस्य निषेधार्थम्। तद्गणे एव, तस्मिन्नेव गणे नृणमन इति शब्दोऽपि पठितः। आम्, तर्हि नृणमन शब्दस्यापि णत्वं प्राप्तं स्यात् खलु? आम्, स्यात्। यदि णत्वं प्राप्तं तर्हि एव तस्य निषेधार्थं तत् गणे पाठः कर्तव्यः। आम्, सत्यम्। इदानीं परन्तु वस्तुतः नृणमन इति शब्दे णत्वं कर्तुं शक्नुमः वा? यतः ऋकारे विद्यमानः रेफः न गृह्यते। ग्रहणपक्षे। सत्यं? अग्रहणपक्षे, आम्, सत्यं। तर्हि अत्र वस्तुतः णत्वमेव न कर्तुं शक्यते। तर्हि णत्वं न प्राप्तं चेत् किमर्थं वा क्षुब्नादिगणे अस्य पाठः कर्तव्यः व्यर्थः? आम्, तर्हि सः पाठः कृतः यः, सः पाठः किं ज्ञापयति व्यर्थः सन्? ऋकारात् परे विद्यमानस्यापि नकारस्य णत्वं भवितुमर्हति इति ज्ञापयति। आम्, तर्हि णत्वं प्राप्तम् इदानीम्। अतः तद्निषेधार्थं किं कृतमस्ति? क्षुब्नादिगणे नृणमन इति शब्दः पठितः। सम्यक्? इति कस्य आशयः? अग्रहणवादिनः आशयः। अतः अग्रहणवादिनः अस्माकं मतेऽपि अग्रहणपक्षेऽपि वयं किं कर्तुं शक्नुमः? तत्र ऋकारात् परे विद्यमानस्य नकारस्यापि णत्वं कर्तुं शक्नुमः इति तेन एतावता प्रतिपादितम्। एतावत् स्पष्टम्? आम्, इदानीं ग्रहणवादी किं वदति इत्युक्ते भवता तत्र व्यर्थं सत् तद् ज्ञापयति इति खलु उक्तम्। क्षुब्नादिगणे कृतः पाठः यदि अत्र णत्वं न स्यात्, ऋकारात् परे विद्यमानस्य नकारस्य णत्वं न स्यात्, तर्हि क्षुब्नादिगणे पाठः कृतः व्यर्थः स्यात्। सः पाठः व्यर्थः सन् किं ज्ञापयति इत्युक्ते अत्र ऋकारात् परे विद्यमानस्यापि णत्वं भवति इति ज्ञापयति इति भवता उक्तम्। परन्तु तद् ज्ञापकं तु न भवति इति ग्रहणवादिनः आशयः। किमर्थं तद् ज्ञापकं न भवति इत्युक्ते नृणमन इति शब्दे, नृणमन इति शब्दात् यदा इञ् प्रत्ययः विधीयते तदा इञ् प्रत्यये कृते तस्य यदा वृद्धिः विधीयते, तदा वृद्धिः यदा क्रियते तदा तु नार् इति आकारः रपरः आदिश्यते। सत्यम्? तर्हि इदानीं तत्र रेफः प्राप्तः। तर्हि रेफात् परे विद्यमानस्य नस्य णत्वं स्यात् इदानीम्। अस्तु, सम्यक् णत्वं प्राप्तम्। अतः तद् णत्वं मा भूत् इत्यतः किं कृतमस्ति?
नृनमन इति शब्दः क्षुब्नादिगणे पठितः वर्तते अस्य णत्वस्य निषेधार्थम् इत्यर्थः। आम् अवगतं वा? आम् अतः तत्तु अतः सः हा, पाठः इदानीं न व्यर्थः। हम्म, अतः सः आम् व्यर्थः सन् ज्ञापकः अपि भवितुं नार्हति इति ग्रहणवादिनः आशयः। एवम् अत्र इदानीं प्रश्नः अस्ति वा? आम् तर्हि ग्रहणवादिनः एषः मतः अस्ति यत् हा तर्हि मम प्रश्नः तावदेव अस्ति यत् अत्र नृनमन इत्यत्र शुभ्नादिगणे अस्ति तेन नैव भवति तस्य, किन्तु ये ग्रहणवादिनः सन्ति तेषां मतं भिन्नमस्ति अत्र। सत्यं एवं सत्यं। तर्हि हा द्वयोः अत्र भिन्न भिन्न मतभेदः अस्ति, कारणं हा मतभेदः अस्ति। अस्तु अस्तु हा अत्र तद्धितप्रत्ययस्य योजनेन नत्वं भवति इति तेषां कथनमस्ति इति ग्रहणवादिनः आशयः, ग्रहणवादिनः ग्रहणवादिनः आशयः। आम् सत्यम्। अस्तु अस्तु अग्रहणवादिनः आशयः तु सः एव वर्तते यत् ऋकारात् परेऽपि विद्यमानस्य नकारस्य नत्वं भवितुमर्हति इति तत्र ज्ञापकद्वारा ते दर्शयन्ति अस्तु इति अयं भेदः मतद्वयेऽपि। अस्तु अस्तु तर्हि भिन्नविषयः अस्ति एतत् त्रिपादी तथा च सपादी द्वयोः विचारः एव भिन्नः अस्ति। सत्यं सत्यम्। एवम् आम् आम् आमाम्। तर्हि अवगतं धन्यवादः आचार्य। तर्हि एवं ग्रहणवादिना इदानीं वृद्ध्यर्थमिदं सूत्रं नाम वृद्ध्यर्थं तत्र गणे पाठः कृतः इति उक्तं। तर्हि इदानीम् अग्रहणवादिना यत् प्रतिपादितमासीत् तत्तु गतं, यतः तेन ज्ञापकत्वम् आदाय दर्शितमासीत्, सत्यं खलु? अतः इदानीं सः किं करोति अग्रहणवादी इत्युक्ते अन्यत् किञ्चित् दर्शयति, अन्यत् किञ्चित् ज्ञापकं भवितुमर्हति इति इदानीं प्रयत्नं करोति ज्ञापकत्वं दर्शयितुम्। अग्रहणवादी भाष्यम् अतः आरभ्यते यत् तर्हि तृप्नोति शब्दं पठति इति अन्यः एकः शब्दः स्वीक्रियते तेन। कः शब्दः इत्युक्ते तृप्नोति इति शब्दः। अयं शब्दः अपि यः वर्तते तृप्नोति इति शब्दः सः अपि तत्र क्षुब्नादिगणे एव पठितः, सम्यक् वा? अत्रापि इदानीं किमस्ति तृ इति ऋकारः एव वर्तते, सत्यं। तर्हि अयम् अत्र अस्य पाठः तत्र किमर्थं कृतः इत्युक्ते नकारस्य नत्वं प्राप्तं तद् निषेधार्थं तत्र किं कृतमस्ति क्षुब्नादिगणे अयं शब्दः पठितः, सम्यक् इति अग्रहणवादिनः आशयः। तर्हि अनेनापि सः किं ज्ञापयति इत्युक्ते ऋकारात् परे विद्यमानस्यापि नकारस्य नत्वं भवितुमर्हति इति ज्ञापयति। समानं ज्ञापकत्वं समानं, यथा नृनमन शब्दमादाय तेन ज्ञापकत्वं दर्शितं तथैव इदानीं तृप्नोति शब्दमादाय दर्शयति सः। अवगतं वा? आम् एवमुक्ते सति एकदेशिनः वदन्ति, अग्रहणवादिना एवं प्रतिपादिते एकदेशिनः इदानीं वदन्ति किमिति नृनमन इति यः शब्दः वर्तते नृनमन शब्दोऽपि अत्र ज्ञापकः भवितुमर्हति इति कस्य आशयः? एकदेशिनः आशयः। कथं? वस्तुतः तत्तु इदानीं वृद्ध्यर्थमिति उक्तं खलु, तत्तु वृद्ध्यर्थं पठितः वर्तते इति इदानीम् एतावता प्रतिपादितं। तर्हि कथमिदानीं नृनमन शब्दः तत्र ज्ञापकः भवितुमर्हति इति चेत् तत्र नृनमन शब्दे रसाभ्यां नोणः समानपदे इति णत्वे कर्तव्ये किं यदा तत्र नृनमन शब्दे रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण णत्वं कर्तव्यमस्ति तदा णत्वे कर्तव्ये या वृद्धिः जाता, अत्र पश्यन्तु, अत्र अन्तरङ्ग बहिरङ्ग भावः इदानीं चिन्तनीयः अस्ति। वृद्धि या वर्तते सा बहिरङ्गं कार्यं तत्, णत्वं यदस्ति तत् अन्तरङ्गं कार्यं, सम्यक् वा? तर्हि नृनमन शब्दे रसाभ्यां नोणसमानपदे इत्यनेन सूत्रेण णत्वे कर्तव्ये यद् बहिरङ्गं यद् वृद्धिरूपं कार्यं तद् असिद्धं भवति। णत्वमन्तरङ्गं वृद्धिः बहिरङ्गा, तर्हि असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया
बहिरंगाया वृद्धिः सः णत्वे अन्तरंगे कार्ये कर्तव्ये असिद्धा भवति। सम्यक्। तर्हि रसाभ्याम् इति सूत्रं यदस्ति तत्तु नृ इति ऋकारमेव पश्यति, न तु वृद्धिम्। तस्मात् अत्र इदानीं णत्वप्राप्तिरेव नास्ति नृनमन शब्दे। तर्हि तन्निषेधार्थं क्षुब्नादिगणे पाठः व्यर्थः एव। अतः पाठकरणसामर्थ्यादेव किं ज्ञायते, ऋकारात् परस्यापि नकारस्य णत्वं भवति इति ज्ञायते। आचार्ये, किन्तु अन्तरङ्ग बहिरङ्गं शास्त्रं तु त्रिपाद्यां कृते असिद्धम् अस्ति खलु? पूर्वं प्रति परम् असिद्धमिति केवलम् अत्र चिन्तनम् इत्युक्ते वस्तुतः तदिदानीं चिन्तनं न क्रियमाणम्। अल्पापेक्षम् अन्तरङ्गं, बहुपेक्षं बहिरङ्गम् इति चिन्तनमादाय अत्र अन्तरङ्ग-बहिरङ्गभावः उक्तः अस्ति। आं, तर्हि एकस्मिन् समये एव अत्र वृद्धि तद्दितेष्व अचामादेः अत्र तावदेव खलु आचार्य? आम्, तद्दितेष्व वृद्धिसूत्रम्। आम्, तर्हि वृद्धिसूत्रं तथैव, तथा च रसाभ्यां णोनः समानपदे एकस्मिन् समये एव सूत्रद्वयस्य प्रसक्तिः। तर्हि त्रिपादीसूत्रं तथा च सपादी। एकस्मिन् समये एव न। तर्हि आदौ तत्र किं क्रियते इत्युक्ते वृद्धि जाता, वृद्धि अनन्तरं अधुना तत्र रेफपरकत्वम् अस्ति इत्यतः रसाभ्यां णोनसमानपदे इत्यनेन सूत्रेण णत्वं प्राप्तं। तद् णत्वे कर्तव्ये वृद्धिः असिद्धा। णत्वे कर्तव्ये वृद्धि असिद्धा। सत्यम्। तर्हि रसाभ्यां णोनसमानपदे इति सूत्रदृष्ट्या तु तत्र ऋकारः एव दृश्यते, न तु आर् इति रेफः। यतः तत्र या वृद्धि जाता सा वृद्धिः इदानीं रसाभ्यां णोनसमानपदे इति सूत्रेण नैव ज्ञायते। अवगतं वा? किञ्चित् आचार्य एकवारं वदति वा पुनश्च एतत्? पश्यन्तु इदानीं नृनमन इति शब्दः वर्तते। तत्र नृनमन इति शब्दात् यदा इञ् प्रत्ययः क्रियते तदनन्तरं तद्धितेष्वचामादेः इत्यनेन सूत्रेण किं क्रियते इत्युक्ते आदिवृद्धिः क्रियते। यदा आदिवृद्धिः तत्र क्रियते तदा किं भवति इत्युक्ते रेफसहितः आकारः आदिश्यते, नार् इति भवति। नार्नमन, नार्नमन इति स्थिते तत्र प्रत्ययस्य इकारः मिलति, नार्नमनि इति स्थिते सुबुत्पत्तिः भवति। पुनः तत्र सकारस्य स्थाने रुत्वे विसर्गे च नार्नमनिः इति रूपं साध्यते। अत्र इदानीम् अत्र अस्याम् अवस्थायां ते किं वदन्ति इत्युक्ते यदा वृद्धिः क्रियते तदा वृद्धीकरणानन्तरं तत्र रेफः प्राप्नोति नार् इति। अतः रेफपरकत्वम् अस्ति इत्यतः अत्र वृद्धि किं णत्वं प्राप्नोति। अतः तन्निषेधार्थं किं कृतमस्ति अत्र क्षुब्नादिगणे नृनमन इति शब्दस्य पाठः कृतः वर्तते इति ग्रहणवादिनः आशयः। सम्यक् वा? इदं तु स्पष्टमस्ति खलु? अत्र इदानीं समाधानं किं दीयते इत्युक्ते नृनमन शब्दः यः पठ्यमानः सः अपि ज्ञापकः अत्र भवितुमर्हति। तत्तु वृद्ध्यर्थमिति उक्तं खलु, परन्तु अत्र वृद्धिकरणानन्तरं रेफपरकत्वं प्राप्यते, अतः अवश्यं णत्वं प्राप्तम्। अतः तन्निषेधार्थं तत्र शब्दस्य पाठः कृतः इति उक्तं खलु इति चेत् नास्ति। तत्र वस्तुतः किं वर्तते इत्युक्ते यदा तत्र वृद्धि यदा क्रियते तद्धितेषु चामादेः इत्यनेन सूत्रेण वृद्धिः कृता, तदनन्तरं किं कृतं रसाभ्यां णोनसमानपदे इत्यनेन सूत्रेण णत्वं क्रियमाणमस्ति इदानीं। परन्तु रसाभ्यां णोनसमानपदे इति यत् सूत्रमस्ति तत् सूत्रं तद्धितेषु चामादेः इति सूत्रं न जानाति। किमर्थम् इत्युक्ते तत्र वृद्धिरूपं यत् कार्यं तत् किमस्ति, बहिरङ्गमस्ति।
बहिरङ्गम् नत्वरूपं यत् कार्यं तत् किमस्ति अन्तरङ्गमस्ति। तर्हि असिद्धं बहिरङ्गम् अन्तरङ्गे इति परिभाषया बहिरङ्गाया वृद्धिः सा अन्तरङ्गे णत्वरूपे कार्ये कर्तव्ये असिद्धा भवति। सम्यक् वा? तर्हि आम्। इदानीं रसाभ्यां नोणसमानपदे इति सूत्रदृष्ट्या तत्र किम् अस्ति? वृद्धिकार्यमस्ति, किमस्ति? ऋकारः अस्ति, हा, ऋकारः वृद्धि न जातः हा, तस्य कृते। ऋकारः एव वर्तते, न तु रेफः। सत्यं। तर्हि रसाभ्याम् इति सूत्रं तु नृ इति ऋकारमेव पश्यति। सम्यक्? तर्हि इदानीम् अत्र नत्वप्राप्तिः अस्ति वा नास्ति एव खलु? नास्ति। नास्ति। तर्हि किमर्थं क्षुभ्नादिगणे पाठः कर्तव्यः? व्यर्थः एव खलु। णत्वं नैव प्राप्तं चेत् णत्वनिषेधार्थं वा कुतः पाठः तद्गणे? आम्। सत्यम्। अतः आम्। सः पाठः व्यर्थः। व्यर्थः सन् किं ज्ञापयति इत्युक्ते ऋकारात् परे विद्यमानस्यापि नकारस्य नत्वं भवितुमर्हति इति ज्ञापयति। अतः अत्रापि नृणमन इति शब्देपि ऋकारात् परे विद्यमानस्य नकारस्य नत्वं प्राप्तमस्ति। अतः तन्निषेधार्थं क्षुभ्नादिगणे तस्य शब्दस्य पाठः कृतः। सम्यक्? आम् आचार्य, स्पष्टम्। एवमेव तर्हि इदानीं मातॄणाम् इत्यादिषु अपि किं भवति? ऋकारात् परस्य नकारस्य नत्वं भवितुमर्हति इति सिद्धम्। एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति प्रष्टुं शक्यते। यस्यापि न गृह्यन्ते तस्यापि एषः न दोषः, आचार्यप्रवृत्तिर्ज्ञापयति भवति ऋकारात् नः णत्वमिति यदयं क्षुभ्नादिषु नृणमनशब्दं पठति। नैतदस्ति ज्ञापकम्। नास्ति तद् ज्ञापकं भवितुं नार्हति। किमर्थं? वृद्ध्यर्थमेतत् स्यात् नार्नमनिः। यत् तर्हि तृप्नोति शब्दं पठति इत्युक्ते सति एकदेशे वदति नास्ति यच्चापि नृणमनशब्दं पठति। नृणमनशब्दोऽपि अत्र ज्ञापकः एव। ननु च उक्तं वृद्ध्यर्थमेतत् स्यात्, तत्तु वृद्ध्यर्थमिति उक्तं खलु इति चेत् तदर्थं समाधानं दीयते बहिरङ्गा वृद्धिः अन्तरङ्गं णत्वम् असिद्धं बहिरङ्गम् अन्तरङ्गे। एतावदवगतं वा? आम् आम् स्पष्टम्। इतोपि एकं समाधानमपि दीयते अत्र। अथवा तत्र अष्टाध्याय्यां छन्दसिर्दवग्रहादिति एकं सूत्रमस्ति। किं? छन्दस्यवग्रहात्। तत्र किमुच्यते तेन इत्युक्ते तत्र छन्दसि ऋदवग्रहादित्यत्र ऋत् इति यद् पठ्यमानं तद् लुप्तपञ्चमिकं पदं, पञ्चमीविभक्ति तत्र न श्रूयमाणा अस्ति। अस्तु वा? अत्र इदानीं पश्यन्तु, छन्दसि ऋतः अवग्रहात् इति विभागः। किं? छन्दसि ऋतः अवग्रहात्। सम्यक् वा? इति विभागः वर्तते। तत्र इदानीं किं क्रियते इत्युक्ते अत्र सूत्रे अस्मिन् ऋतः इति योगविभागः क्रियते। ज्ञायमानं वा? किं? ऋकारात् तत्र ऋतः इति एकः योगविभागः क्रियते। तस्य कः अर्थः इत्युक्ते ऋकारात् परस्य नस्य णत्वं भवति इति सूत्रस्य अर्थः। सम्यक्? तर्हि मातॄणाम् इत्यत्र अनेन योगविभागेनापि णत्वं साधयितुं शक्यते इति इतोपि एकं समाधानान्तरमपि दीयते। अवगतं वा?
योगविभागः एवमपि भवति वा? ऋतः इति मध्ये अस्ति किल छन्दसि ऋतः अवग्रहात् इति तु सत्यम्। मध्यस्थः ऋतः इत्यस्य अपि एवं योगविभागः भवति वा इति। आमां भवितुमर्हति। तर्हि इत्युक्ते पृथगेव ऋतः एकं इति पदं खलु भिन्नं तद्। सूत्रम्। आम् हम्म। अस्तु, तर्हि ऋतः इति भिन्नम्, अनन्तरं छन्दस्य अवग्रहात् इति भिन्नम्। हा सत्यम्। अस्तु। तर्हि सूत्रद्वयं करणीयम् आचार्ये, सूत्रद्वयं। सत्यं सत्यं योगविभागः क्रियते इत्यतः सूत्रद्वयं भवति। केवल ऋतः इत्यनेन णत्वम् इति भवति इति वा? तर्हि सत्यं सत्यं ऋतः तर्हि इत्यनेन सूत्रेण ऋकारात् परे विद्यमानस्य ऋकारस्य णत्वं भवति इत्यर्थः तस्य सूत्रस्य। तर्हि तर्हि रसाभ्यां तत् नोणः सूत्रं समान ऋतः नूनो किं किं? ऋतः नूनो भवति इति सूत्रं भवति। हा आम्। सत्यम्। आम् तथैव मम प्रश्नः अस्ति, तत्र अनुवृत्तिः कस्य स्वीकरणीयं तर्हि स्वीकरणीया अनुवृत्तिः ऋत इत्यत्र? नोणः। नोणः इति एव आम्। समानपदे? हा समानपदे इत्यपि स्वीकर्तुं शक्यते, तत्तु अस्ति एव, समानपदे एव णत्वं भवति खलु। आम् तथैव प्रश्नः। हम्म। आम् अस्तु अस्तु आचार्य। एषा तु सिद्धान्तः नास्ति खलु आचार्य? सिद्धान्तः समाधानमेव सत्यम्, एकदेशिनः एषा आशयः। एकदेशिनः आशयः। आमाम्। अथवा न सिद्धान्तः सिद्धान्तः अपि भवति, एवं सत्यं सिद्धान्तः एव। सिद्धान्तः एव। आमाम्। आम् अस्तु आचार्य, पुनः एकवारं पठामः आचार्य। आमाम्। यतः इदानीम् इदम् अन्तिमं समाधानमस्ति। इत्युक्ते णत्वविषये इदम् अन्तिमं समाधानम्। आम् अस्तु वा? तर्हि एतावद् स्पष्टम् इति भावयामि। अद्य एतावद् भवतु, अत्र समापयामः, अग्रिमं श्वः अनुवर्तयामः। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। धन्यवादः। राम राम सर्वेभ्यः। धन्यवादः। धन्यवादः आचार्य। धन्यवादः। नमस्कारः आचार्य। शुभदिनम्।